हरिः ॐ। नमस्ते रुद्रमन्यव उतोत इखवे नमः। बाहुभ्यामुतते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वासन्तमया गिरिशन्ताभिचाकशीः। जामिखुं गिरिशन्तहस्ते बिभर्ख्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसीः। पुरुखं जगत शिवेन वचसा त्वा गिरिशाच्छवदामसि। जथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत। अध्यवोचदधिवक्ता प्रथमो दैव्यभिखक। अहिंश्च सर्वाञ्जम्भयन् सर्वाश्च जा तु धान्यो धराचीः। परासुवा असौजस्ताम्र अरुण उत बभ्रुः सुमङ्गलः। जे चैनगुं रुद्रा अभितो दिक्षुसरिताः। सहस्रशो वैखागुंहेड ईमहे। असौजो वसर्पति नीलग्रीवो विलोहितः। उतैनङ्गोपा अदृशरन्नदृशरन्नुदहार्जः। सदृष्टो मृडयाति नः। नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे। अथो जे अस्य सत्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरार्त्न्योर्जम्म। जाश्च ते हस्त इखवः पराता भगवो वप। विजयं धनुः कपर्दिनो विशल्यो बाणवा उत। अनेशन्नस्य जा इखव आभुरस्य निखङ्गधिः। जाते हेतिर्मीढुश्च महस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो ज इखुधिस्तवारे असमान्निधेहितं। अवतत्यधनुष्टवगुं सहस्राक्षशते खुधे। निषेर्जशल्यानां मुखा शिवो नः सुमना भव। नमस्त आयुधायानातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने। मानो महान्तमुतमानो अर्भकं मान उक्षन्त मुतमान उक्षितं मानो वधीः पितरं मोतमातरं मानः। प्रियास्तन्वोर्द्ररीरिखः। मानस्तोके तनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः। मानो वीरान् रुद्रभामिनो वधीरेह विखमन्तः। सदमित्वा हवामहे। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्य हरिकेशेभ्यः पशूनां पतये नमो नमः। शक्पिञ्जरायत्विखीमते पथीनां। पतये नमो नमो हरिकेशाय पवीतिने पुष्टानां पतये नमो नमो बभ्लुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः। सूतायाहन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधी नां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोखा या क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नायतया धावते सत्त्वनां पतये नमो नमः। सहमानाय व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निखङ्गिण इखुधिमते तस्कराणां पतये नमो नमः। श्रेकायुभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसि मद्भ्यो नक्तञ्चरद्भ्यो विक्रेन्तानां पतये नमः। नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इखुमद्भ्यो धन्वायभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो स्यद्भ्यश्च वो नमो नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः। स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः। शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः। सभाभ्यः सभापतिभ्यश्च वो नमो नमोऽश्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः। सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः। क्षत्रिभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः। नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः। श्वनिभ्यो मृगायुभ्यश्च वो नमो नमः। श्वभ्यः श्वपद्भ्यश्च वो नमो नमो भवाय च रुद्राय च नमः। शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः। कपर्दिने च व्युक्तकेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमो। गिरिशयाय च शिपिविष्टाय च नमो। मीढुष्टमाय चेखुमते च नमो। ह्रस्वाय च वामनाय च नमो। बृहते च बर्खीयसे च नमो। वृद्धाय च सवृधे च नमोऽग्र्या य च प्रथमाय च नम आशवे चाजिरा य च नमः शीघ्र्याय च शेभ्या य च नम ऊर्म्याय चावस्वन्या य च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च परजाय च नमो। मध्यमाय चापगल्भाय च नमो। जघन्याय च बुध्न्याय च नमः। सोऽभ्याय च प्रतिसर्जाय च नमो। जाम्याय च क्षेम्या य च नमः। श्लोक्याय चावसान्या य च नम उर्वर्ज्याय च खल्याय च नमो वन्या य च कक्ष्याय च नमः। श्रवाय च प्रतिश्रवाय च नम आशुखेण य चाशुरथाय च नमः। शूराय च बभेदिने च नमो। बिल्मिने च कवचिने च नमो। वर्मिणे च वरूथिने च नमः। श्रुताय च श्रुतसेनाय च नमो। दुन्दुभ्याय च हनन्याय च नमो। धृष्णवे च परमृषाय च नमो। निखङ्गिणे च खुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः। स्वायुधाय च सुधन्वने च नमः। श्रुत्याय च पथ्याय च नमः। काट्याय च नीप्याय च नमः। कुल्याय च सरस्याय च नमो। नादेयाय च वैशन्ताय च नमः। कूप्याय च वट्याय च नमो। वीध्र्याय च तप्या य च नमो। मेघ्याय च विद्युत्याय च नमो। वर्ख्याय च वर्ख्याय च नमो। वात्याय च रेक्ष्म्या य च नमो। वास्तव्याय च वास्तुपाय च नमः। सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः। शङ्गवे च पशुपतये च नम। उग्राय च भीमा य च नमोऽग्रे वधाय च दूरे वधा य च नमो। हन्त्रे च हनीयसे च नमो। वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। शम्भवाय च मयोभवाय च नमः। शङ्कराय च मयस्कराय च नमः। शिवाय च शिवतराय च नमः। पार्जाय च वार्जाय च नमः। प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः। शक्प्याय च फेन्याय च नमः। सिकत्या य च परवाह्याय च नमः। किगुंशिलाय च क्षयणाय च नमः। कपर्दिने च पुलस्तये च नम। इरिण्या य च परपथ्याय च नमो व्रज्या य च गोष्ठ्याय च नमस्तल्प्या य च गेह्जाय च नमो हृदज्जाय च निवेक्ष्प्याय च नमः। काट्याय च गह्वरेष्ठाय च नमः। शुक्याय च हरित्याय च नमः। पागुंसव्याय च रजस्याय च नमो लोप्याय चोलप्या य च नम ऊर्व्याय च सूर्व्याय च नमः। पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च भिघ्नते च नम आखिदते च प्रखिदते च नम इखुकृद्भ्यो धनुःकृद्भ्यश्च वो नमो नमो वः। किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः। द्रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानामेखां पशूनां मा भेर्मारोङ्मोचनः किञ्चन ममत। इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतीः। जथा शमसद्विपदे चतुःपदे विश्वं पुष्टाङ्ग्रामे अस्मिन्ननातुरम्। जाते रुद्रशिवा तनुः शिवा विश्वाः भेखजी शिवारुतस्य भेखजीतया नो मृडजीवसे। परिणो रुद्रस्य हेतृवृणक्तु परितवेखस्य दुर्मतिरघायोः। अवस्थिरामघवद्भ्यस्तनुखवमीढ्वस्तोका यतनयाय मृड। मीढुष्टमशिवतमशिवो नः सुमना भव। परमे वृक्ष आयुधन्निधाय कृत्तिं वसान चरपिनाकं बिभ्रदा गहि। विकिर्द्रविलोहित नमस्ते अस्तु भगवः। जास्ते सहस्रगुं हेतयोन्यमसमन्निवपन्तु ताः। सहस्राणि सहस्रशो बाह्वोस्तव हेतयः। तासामीशानो भगवः पराचीना मुखाकृधि। असङ्ख्याता सहस्राणि जे रुद्रा अधिभूम्याम्। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। नीलग्रीवाः शितिकण्ठादिवग्गुं रुद्रा उपश्रिताः। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। जे वृक्षे कुशकपिञ्जराणि लग्रीवा विलोहिताः। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। जे भूतानामधिपतयो विशिखासः कपर्दिनः। ते खागुं सहस्रयोजने वधन्वानि तन्मसे। जे पथां पथि रक्षय ऐलवृदा। आयुर्जुधः। तेखागुं सहस्रयोजने वधन्वानि तन्मसे। जे तीर्थानि प्रचरन्ति श्रेकाहस्तानि खङ्गिणः। तेखागुं सहस्रयोजने वधन्वानि तन्मसे। जेन्नेह विविध्यन्ति पात्रे खुपिबतो जनान्न। तेखागुं सहस्रयोजने वधन्वानि तन्मसे। ज एतावन्तश्च भूयागुंसश्च दिशो रुद्रावृतस्थिरे। तेखागुं सहस्रयोजने वधन्वानि तन्मसे। नमोऽस्तु रुद्रेभ्यो जे दिविजेखं वरेखमिखवः। तेभ्यो दश पराचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विक्ष्मोजश्च नो द्वेष्टितमे खञ्जं भेदध्मः। नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखां वात इखवः। तेभ्यो दश पराचीर्दश दक्षिण दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विक्ष्मोजश्च नो द्वेष्टितमे खञ्जं भेदध्मः। नमोऽस्तु रुद्रेभ्यो जे पृथिव्याञ्जेखामन्नमिखवः। तेभ्यो दश पराचीर्दश दक्षिण दश प्रतीचीर्दशो देचीर्दशोर्ध्वाः। तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्द्विक्ष्मोजश्च नो द्वेष्टितमे खञ्जं भेदध्मः। हरिः ॐ मा।